ओम श्री गणेश शारद सद्गुरु मंगलमूर्तिभ्यो नमः। ओम अथ कृष्ण यजुर्वेदीय तैत्तिरीय शाखांतर्गत तैत्तिरीयोपनिषत् अथ शांति पाठः। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ अथ शिक्षावल्ली प्रथमोऽनुवाकः। हरिः ॐ। शं नो मित्रः शं वरुणः शं नो भवत्वर्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः इति प्रथमोऽनुवाकः। अथ द्वितीयोऽनुवाकः। ॐ शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तः शिक्षाध्यायः इति द्वितीयोऽनुवाकः। अथ तृतीयोऽनुवाकः। सह नौ यशः सह नौ ब्रह्मवर्चसम् अथा तत्संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासंहिता इत्याचक्षते। अथाधिलोकम् पृथिवीः पूर्वरूपम् द्यौरुत्तररूपम् आकाशः सन्धिः वायुः सन्धानम् इत्यधिलोकम्। अथाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपः सन्धिः वैद्युतः सन्धानम् इत्यधिज्योतिषम्। अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनगं सन्धानम् इत्यधिविद्यम्। अथाधिप्रजम् माताः पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगं सन्धानम् इत्यधिप्रजम्। अथाध्यात्मम् अधराहनुः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम्। इतीमा महासंहिताः य एवम् एता महासंहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन इति तृतीयोऽनुवाकः। अथ चतुर्थोऽनुवाकः। यश्छन्दसां वृषभो विश्वरूपः छन्दोभ्यो अधिमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणः कोशोऽसि
मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना उर्वाणा चीरमात्मनः वासागंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा गमायन्तु ब्रह्मचारिणः स्वाहा गमायन्तु ब्रह्मचारिणः स्वाहा यशोजने स्वानि स्वाहा श्रेयान्यस्य सोसानि स्वाहा तन्त्वा भगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहं त्वयि मृजे स्वाहा यथा आपः प्रवथायन्ति यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व इति चतुर्थोऽनुवाकः। अथ पञ्चमोऽनुवाकः। भूर्भुवः सुवरिति वा एतास्तिस्रो व्याहृतयः तासामहस्मैतां चतुर्थीं महाचमस्य प्रवेदयते मह इति तद्ब्रह्मा स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुव इति अन्तरिक्षम् सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोकाः महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भूरिति वा ऋचः भुव इति सामानि सुवरिति यजुगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्था चतस्रश्चतस्रो व्याहृतयः तायो वेद स वेद ब्रह्मा सर्वे अस्मै देवाः बलिम् आवहन्ति इति पञ्चमोऽनुवाकः। अथ षष्ठोऽनुवाकः। स य एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके यः एष स्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्य शीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दम् शान्ति समृद्धममृतम् इति प्राचीनयोग्योपास्व इति षष्ठोऽनुवाकः। अथ सप्तमोऽनुवाकः। पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा
इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानोऽपान उदानः समानः चक्षुश्रोत्रम् मनो वाक्त्वक् चर्ममागं सर्गस्नावास्ति मज्जा एतदधिविधाय ऋषिरवोचत् पाङ्क्तं वा इदगं सर्वम् पाङ्क्तेनैव प्राङ्क्तग्गः शृणोतीति इति सप्तमोऽनुवाकः। अथ अष्टमोऽनुवाकः। ओमिति ब्रह्मा ओमितीदगं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्यो श्रावयेत्या श्रावयन्ति ओमिति सामानि गायन्ति ओगं शोमिति शस्त्राणि शगंसन्ति ओमित्यध्वर्युः प्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रम् अनुजानाति ओमिति ब्रह्मणः प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति इति अष्टमोऽनुवाकः। अथ नवमोऽनुवाकः। ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अधिधयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धि तपस्तद्धि तपः इति नवमोऽनुवाकः। अथ दशमोऽनुवाकः। अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगं सवर्चसं सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम् इति दशमोऽनुवाकः। अथ एकादशोऽनुवाकः। वेदमनुच्याचार्योऽन्ते वासि न मनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनम् आहृत्य प्रजातन्तुं मा व्यवच्छेत्सीः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्यै न प्रमदितव्यं स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यं देवपितृकार्याभ्यां न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेयागंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् आदेयम् अश्रद्धया अदेयम् श्रिया ह्रियादेयम् धियादेयम् संविदादेयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः
आयुक्ताः अलूक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलूक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एष वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् इति एकादशोऽनुवाकः। अथ द्वादशोऽनुवाकः। शं नो मित्रः शं वरुणः शं नो भवत्वर्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीन्वाम् आवीद्वक्तारम्। ॐ शान्ति शान्ति शान्तिः इति द्वादशोऽनुवाकः। इति शिक्षावल्ली समाप्ता। अथ ब्रह्मानन्दवल्ली अथ द्वितीयोऽध्यायः शान्तिपाठः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अथ प्रथमोऽनुवाकः। ॐ ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्नेरापः अद्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषो अन्नरसमयः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयम् उत्तरः पक्षः अयम् आत्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति इति प्रथमोऽनुवाकः। अथ द्वितीयोऽनुवाकः। अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीगं श्रिताः अथो अन्नेनैव जीवन्ति अथैनदपि यन्त्यन्ततः अन्नगं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते सर्वं वै ते अन्नमाप्नुवन्ति ते अन्नं ब्रह्मोपासते अन्नगं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते अन्नाद् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेत्ति च भूतानि तस्मादन्नं तदुच्यते इति तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः तस्य प्राणः एव शिरः व्यानो दक्षिणः पक्षः
अपान उत्तरः पक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति इति द्वितीयोऽनुवाकः। अथ तृतीयोऽनुवाकः। प्राणं देवा अनुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविदः तस्य यजुरेव शिरः ऋग्दक्षिणः पक्षः सामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति इति तृतीयोऽनुवाकः। अथ चतुर्थोऽनुवाकः। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मान्मनोमयात् अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा महः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति इति चतुर्थोऽनुवाकः। अथ पञ्चमोऽनुवाकः। विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् विज्ञानमयात् अन्योन्तर आत्मा आनन्दमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविदः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति इति पञ्चमोऽनुवाकः। अथ षष्ठोऽनुवाकः। असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातो अनुप्रश्नाः उता विद्वानमुं लोकं प्रेत्य कश्चन गच्छति अहो विद्वानमुं लोकं प्रेत्य कश्चित् समश्नुता सोऽकामयत बहुस्यां प्रजा ये येति सतपोतप्यत सतपः
स्तप्त्वा इदगं सर्वम् असृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्चत्यच्चाभवत् निरुक्तं च निरुक्तं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च सत्यं चानृतं च सत्यमभवत् यदिदं किञ्च तत्सत्यमित्याचक्षते तदप्येष श्लोको भवति इति षष्ठोऽनुवाकः। अथ सप्तमोऽनुवाकः। असद्वा इदमग्र आसीत् ततो वै सत् अजायत तदात्मानगस्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतं रसो वै सः रसगह्येवायं लब्ध्वा आनन्दी भवति को ह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्द याति यदा ह्येवैष एतस्मिन्नदृश्ये अनात्म्ये अनिरुक्ते अनिलयने अभयं प्रतिष्ठां विन्दते अतसोभयं गतो भवति यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते अथ तस्य भयं भवति तत्त्वेव भयं विदुषो अमन्वानस्य तदप्येष श्लोको भवति इति सप्तमोऽनुवाकः। अथ अष्टमोऽनुवाकः। भीषास्माद्वातः पवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति सैषानन्दस्य मीमांसा भवति युवा स्यात् साधु युवाध्यायकः आशिष्टो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतं मानुषाः आनन्दाः सह एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवः गन्धर्वाणामानन्दः श्रोत्रियस्य च अकामः तस्य ते ये शतं देवगन्धर्वाणामानन्दाः सः एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य च अकामः तस्य ते ये शतं पितॄणां चिरलोकलोकानाम् आनन्दाः सः एक आजानजानां देवानामानन्दः श्रोत्रियस्य च अकामः तस्य ते ये शतं आजानजानां देवानामानन्दाः न एकः कर्म देवानामानन्दः ये कर्मणा देवान् अपि यन्ति श्रोत्रियस्य च अकामः तस्य ते ये शतं कर्म देवानामानन्दः सः एको देवानामानन्दः श्रोत्रियस्य च अकामः तस्य ते ये शतं देवानामानन्दाः सः एकः इन्द्रस्यानन्दः श्रोत्रियस्य च अकामः तस्य ते ये शतम् इन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य च अकामः तस्य ते ये शतं बृहस्पतेरानन्दाः स एकः प्रजापतेः आनन्दः श्रोत्रियस्य च अकामः तस्य ते ये शतं प्रजापतेः आनन्दाः स एको ब्रह्मण आनन्दः श्रोत्रियस्य च अकामः तस्य स यश्चायं पुरुषे स यश्चासावादित्ये स एकः स य एवंवित् अस्मात् लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति
एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति इति अष्टमोऽनुवाकः। अथ नवमोऽनुवाकः। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति। एतगं हवावन तपति किमहगं साधुना करवम् किमहं पापमकरवमिति स य एवं विद्वानेते आत्मानग्गः स्पृणुते उभेहि एवैष एते आत्मानग्गः स्पृणुते य एवं वेद इत्युपनिषत्। इति नवमोऽनुवाकः। इति शान्तिपाठः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनौ अधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। इति ब्रह्मानन्दवल्ली समाप्ता। अथ भृगुवल्ली। अथ तृतीयोऽध्यायः। प्रथमोऽनुवाकः। अथ शान्तिपाठः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। भृगुर्वै वारुणिः वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तस्मा एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति। तगुंहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति। सतपोतप्यत सतपस्तप्त्वा। इति प्रथमोऽनुवाकः। अथ द्वितीयोऽनुवाकः। अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्यभिसंविशन्तीति। तद्विज्ञाय पुनरेव वरुणं पितरम् उपससार अधीहि भगवो ब्रह्मेति। तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति। सतपोतप्यत सतपस्तप्त्वा। इति द्वितीयोऽनुवाकः। अथ तृतीयोऽनुवाकः। प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यभिसंविशन्तीति। तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति। तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति। सतपोतप्यत सतपस्तप्त्वा। इति तृतीयोऽनुवाकः। अथ चतुर्थोऽनुवाकः। मनो ब्रह्मेति व्यजानात् मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयन्त्यभिसंविशन्तीति। तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति। तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति। सतपोतप्यत सतपस्तप्त्वा। इति चतुर्थोऽनुवाकः। अथ पञ्चमोऽनुवाकः। विज्ञानं ब्रह्मेति व्यजानात् विज्ञानाद्येव खल्विमानि भूतानि जायन्ते
విజ్ఞానేన జాతాని జీవంతి విజ్ఞానం ప్రయంత్యభిసంవిశంतीति తద్విజ్ఞాయ పునరేవ వరుణం పితరముపససార అధీహి భగవో బ్రహ్మేతి తగుంభోవాచ తపసా బ్రహ్మ విజిజ్ఞాసస్వ తపో బ్రహ్మేతి సతపోతప్యత సతపస్తప్త్వా ఇతి పంచమోనువాకః. అథ షష్ఠోనువాకః. ఆనందో బ్రహ్మేతి వ్యజానాత్ ఆనందాధ్యేవ ఖల్విమాని భూతాని జాయంతే ఆనందేన జాతాని జీవంతి ఆనందం ప్రయంత్యభిసంవిశంतीति సైషా భార్గవీ వారుణీ విద్యా పరమే వ్యోమన్ ప్రతిష్ఠితా సయ ఏవం వేద ప్రతిష్ఠతి అన్నవానన్నాదో భవతి మహాన్ భవతి ప్రజయా పశుభిర్బ్రహ్మవర్చసేన మహాన్ కీర్త్యా ఇది షష్ఠోనువాకః. అథ సప్తమోనువాకః. అన్నం న నింద్యాత్ తద్వ్రతం ప్రాణో వా అన్నం శరీరమన్నాదం ప్రాణే శరీరం ప్రతిష్ఠితం శరీరే ప్రాణః ప్రతిష్ఠితః తదేతదన్నమన్యే ప్రతిష్ఠితం స ఏతదన్నమన్యే ప్రతిష్ఠితం వేద ప్రతిష్ఠతి అన్నవానన్నాదో భవతి మహాన్ భవతి ప్రజయా పశుభిర్బ్రహ్మవర్చసేన మహాన్ కీర్త్యా ఇది సప్తమోనువాకః. అథ అష్టమోనువాకః. అన్నం న పరిచక్షీత తద్వ్రతం ఆపో వా అన్నం జ్యోతిరన్నాదం అప్సు జ్యోతిః ప్రతిష్ఠితం జ్యోతిష్యాపః ప్రతిష్ఠితాః తదేతదన్నమన్యే ప్రతిష్ఠితం స ఏతదన్నమన్యే ప్రతిష్ఠితం వేద ప్రతిష్ఠతి అన్నవానన్నాదో భవతి మహాన్ భవతి ప్రజయా పశుభిర్బ్రహ్మవర్చసేన మహాన్ కీర్త్యా ఇది అష్టమోనువాకః. అథ నవమోనువాకః. అన్నం బహుకుర్వీత తద్వ్రతం పృథివీ వా అన్నం ఆకాశో అన్నాదః పృథివ్యాం ఆకాశ ప్రతిష్ఠితః ఆకాశే పృథివీ ప్రతిష్ఠితా తదేతదన్నమన్యే ప్రతిష్ఠితం స ఏతదన్నమన్యే ప్రతిష్ఠితం వేద ప్రతిష్ఠతి అన్నవానన్నాదో భవతి మహాన్ భవతి ప్రజయా పశుభిర్బ్రహ్మవర్చసేన మహాన్ కీర్త్యా ఇది నవమోనువాకః. అథ దశమోనువాకః. న కంచన వసతౌ ప్రత్యాచక్షీత తద్వ్రతం తస్మాద్యయా కయా చ విధయా బహ్వన్నం ప్రాప్నుయాత్ ఆరాధ్యస్మా అన్నమిత్యాచక్షతే ఏతద్వై ముఖతో ఓన్నగం రాద్ధం ముఖతోస్మాన్నగం రాధ్యతే ఏతద్వై మధ్యతో ఓన్నగం రాద్ధం మధ్యతోస్మాన్నగం రాధ్యతే ఏతద్వా అంతతో ఓన్నగం రాద్ధం అంతతోస్మాన్నగం రాధ్యతే య ఏవం వేద క్షేమః ఇతి వాచి యోగక్షేమ ఇతి ప్రాణాపానయోః కర్మేతి హస్తయోః గతిరితి పాదయోః విముక్తిరితి పాయౌ ఇతి మానుషీః సమాజ్ఞాః అథ దైవీః తృప్తిరితి పృష్టౌ బలమితి విద్యుతి యశః ఇతి పశుషు జ్యోతిరితి నక్షత్రేషు ప్రజాపతిరమృతమానంద ఇత్యుపాస్తే సర్వమిత్యాకాశే తత్ప్రతిష్ఠేత్యుపాసీత ప్రతిష్ఠావాన్ భవతి తన్మహ ఇత్యుపాసీత మహాన్ భవతి తన్మన ఇత్యుపాసీత
మానవాన్ భవతి తన్నమ ఇత్యుపాసీత నమ్యంతే అస్మై కామాః తద్బ్రహ్మేత్యుపాసీత బ్రహ్మవాన్ భవతి తద్బ్రహ్మణః పరిమర ఇత్యుపాసీత పర్యేణ మ్రియంతే ద్విషంతః సపత్నాః పర్యే అప్రియా భ్రాతృవ్యాః స యశ్చాయం పురుషే యశ్చాసావాదిత్యే స ఏకః స య ఏవం విత్ అస్మాత్ లోకాత్ ప్రేత్య ఏతమన్నమయమాత్మానముపసంక్రమ్య ఏతం ప్రాణమయమాత్మానముపసంక్రమ్య ఏతం మనోమయమాత్మానముపసంక్రమ్య ఏతం విజ్ఞానమయమాత్మానముపసంక్రమ్య ఏతమానందమయమాత్మానముపసంక్రమ్య ఇమాన్ లోకాన్ కామాన్ని కామరూప్యనుసంచరన్ ఏతత్ సామగాయన్నాస్తే హా ఊ హా ఊ హా ఊ అహమన్నమహమన్నమహమన్నం అహమన్నాదో అహమన్నాదో అహమన్నాదః అహగ్గశ్లోకకృత్ అహగ్గశ్లోకకృత్ అహమస్మి ప్రథమజారుతాస్య పూర్వం దేవేభ్యో అమృతస్య నాభా ఈ యో మా దదాతి స ఇదేవమా వాహ అహమన్నమన్నమదంతమాద్మి అహం విశ్వం భువనమభ్యభవాం సువర్ణజ్యోతిః య ఏవం వేద ఇత్యుపనిషత్ ఇతి దశమోనువాకః ఇతి భృగువల్లీ సమాప్తా ఇతి శాంతిపాఠః ఓం సహనావవతు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినౌ అధీతమస్తు మా విద్విషావహై ఓం శాంతి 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 సమాప్తా ఇయం కృష్ణయజుర్వేదీయ తైత్తరీయోపనిషత్. కృష్ణ యజుర్వేదంలోని తైత్తరీయ శాఖలో మంత్రభాగంలోని 8, 9, 10 అధ్యాయముల్లోని 3 వల్లీలు 31 అనువాకములుగా గల తైత్తరీయ ఉపనిషత్ ముగిసినది. హరి ఓం తత్సత్.